वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते भवद्भ्यः सर्वेभ्यः स्वागतं व्याहरामि। अहं श्रीपादसुब्रह्मण्यः हैदराबाद नगरात् आगतवान्। हैदराबाद नगरे पोट्टि श्रीरामुलु तेलुगु विश्वविद्यालये संस्कृत आचार्यः अहमस्मि। अद्य दाधाग्वधाप् इति सूत्रविषये प्रथमः पाठ्यांशः मया अध्याप्यते। अस्मिन् पाठ्यांशे एते प्रधानांशाः वर्तन्ते। दाधाग्वधाप् इति सूत्रस्य सिद्धान्तकौमुदीरीत्या सामान्यतः अर्थः भवतां सौकर्याय विव्रियते। घुसौज्ञायां प्रकृतिग्रहणं षिदर्थं प्रणिदयते प्रणिधयते। घुसौज्ञायां प्रकृतिग्रहणं षिद्विकृतार्थम् इति भारद्वाजीयं वार्तिकं। विकृतार्थमपि प्रकृतिग्रहणं कर्तव्यं, प्रणिदाता प्रणिधाता। अनन्तरं दाधा प्रकृतयः इत्यत्र कथं विग्रहः इति उच्यते। ईदूतौ च सप्तम्यर्थे इति सूत्रात् अर्थग्रहणम् अनुवर्त्य प्रकृतिग्रहणं प्रत्याख्यातुं शक्यते वा इत्याशङ्क्य न शक्यते इत्युच्यते। अनन्तरं प्रकृतिग्रहणं न कर्तव्यं, षिदर्थेन नार्थः इत्युच्यते। अनन्तरं प्रनिमिनोति प्रनिमीनाति इत्यादि स्थले कुतः घुसौज्ञा न भवति इति आशङ्क्य समाधानमपि उच्यते। एते मुख्याः अंशाः वर्तन्ते अस्मिन् पाठ्यांशे। इदानीम् अस्य पाठ्यांशस्य उपोद्घातः संक्षेपेण मया उच्यते। दाधाग्वधाप् इति सूत्रस्य प्रथमतः सामान्यतः अर्थः विव्रियते। दाधाः घु अदाप् इति पदच्छेदः इति। सिद्धान्तकौमुद्यां ध्येयात् इति रूपं तत्र उदाहरणरूपतया प्रदर्शितं, तदपि मया विव्रियते। एवं घुसौज्ञायां प्रकृतिग्रहणं कर्तव्यम् इति वार्तिकम् आरब्धं। किमर्थमित्युक्तौ षिदर्थमित्युक्तं। षिति प्रत्यये परे दो धातोः आत्वं न भवति, देङ् धातोः आत्वं न भवति, धेट् धातोः आत्वं न भवति। षिति प्रत्यये परे ते धातवः तथैव भवन्ति दो दे धे इति। तत्र घुसौज्ञार्थं सूत्रे प्रकृतिग्रहणं कर्तव्यमिति। प्रणिदयते इत्यत्र देङ् रक्षणे इत्यस्मात् धातोः लटि तप्रत्यये शपि। तत्र आत्वस्य अप्रवृत्तेः दे इत्यैव अवस्थितेः तत्र कथं घुसौज्ञा भवति। घुसौज्ञायाः अभावे नेर्गदनद पतपद इत्यादि सूत्रेण कथं नेह नकारस्य णत्वं भवति इत्याशङ्कां कृत्वा प्रकृतिग्रहणं कर्तव्यमिति तत्र समाधानम् उच्यते। एवं प्रणिधेयते इत्यत्रापि। इदं वार्तिकं वार्तिककारैः उक्तं घुसौज्ञायां प्रकृतिग्रहणं षिदर्थमिति। अन्यद् वार्तिकं वर्तते भारद्वाजीयं वार्तिकं घुसौज्ञायां प्रकृतिग्रहणं षिद्विकृतार्थमिति।
केवलं षिदर्थमेव प्रकृतिग्रहणं नास्ति, किन्तु विकृतार्थमपि प्रकृतिग्रहणं कर्तव्यमिति। कुत्र इत्युक्तौ विकृतार्थं प्रकृतिग्रहणं प्रणिधाता प्रणिधाता इत्यादौ। दो धातोः दे धातोः तृच् प्रत्यये आत्वे दातृ प्रानिदातृ इति जाते तत्र अयम् आकारः विकृतः अर्थात् लाक्षणिकः। लक्षणप्रतिपदोक्तयोः प्रतिपदोक्तस्यैव ग्रहणमिति परिभाषया अस्य दारूपस्य दाधाग्वदापिति सूत्रे ग्रहणं नास्ति। घुसंज्ञायाः अभावे कथं नत्वं भवति इत्याशङ्क्य विकृतार्थमपि प्रकृतिग्रहणं कर्तव्यम् इत्युक्तत्वात् लाक्षणिकस्य आकारस्य स्वीकारात् नाम लाक्षणिक आकारघटित दारूपस्यापि घुसंज्ञा संभवात् नेर्गदनद इत्यादि सूत्रेण नत्वं सिद्ध्यति, प्रणिधाता इति भवति, एवं प्रणिधाता इत्यपि। अनन्तरं मया दाधाप्रकृतयः इत्यत्र विग्रहं प्रदर्श्यते। कुत इति चेत् केवलं षिदर्थं वा भवतु अथवा षिद्विकृतार्थं वा भवतु सूत्रे प्रकृतिग्रहणं कर्तव्यम् इत्युक्तौ सूत्रम् एवं परिवर्तितं भवति। दाधाप्रकृतयः घ्वदाप् अथवा दाधाप्रकृतयो घ्वदाप् इति सूत्रं परिवर्तितं भवति। तदानीं दाधाप्रकृतयः इति पदच्छेदः कथं वा तत्र विग्रहः वक्तव्यः इति मया उच्यते। एवम् अर्धग्रहणम् अनुवर्त्य सूत्रे अस्मिन् नाम ईदूतौ च सप्तम्यर्थे इति सूत्रात् अर्थग्रहणम् अनुवर्त्य इदं प्रकृतिग्रहणं नावश्यकमिति आशंका क्रियते। दाधारूपाणां ये अर्थाः भवन्ति तेषामपि नाम तदर्थविशिष्टानामपि घुसंज्ञा भवति इत्युच्यते। एवं रीत्या उक्तौ प्रकृतिग्रहणं नावश्यकमिति आशङ्क्य तथा नास्ति, प्रकृतिग्रहणम् आवश्यकमेव, प्रकृतिग्रहणं प्रत्याख्यातुं न शक्यते इति समाधानम् उच्यते। अनन्तरं प्रकृतिग्रहणं न कर्तव्यमिति महाभाष्योक्तरीत्या विव्रियते। षिदर्थेन अर्थात् प्रणिधयते प्रणिधयते इत्यादौ यत् प्रयोजनं प्रदर्शितं तत्र नावश्यकमिति तत्र उच्यते। तत्र नेर्गदनदपद घुमास्यते इत्यत्र घु मा इत्यनयोर्मध्ये प्रकृतिग्रहणं क्रियते, अवश्यं तत् कर्तव्यं। घुप्रकृतिमा इत्युच्यते, अतः तेनैव लक्ष्यसिद्धिः। अतः सूत्रे अस्मिन् घुसंज्ञासूत्रे अस्मिन् प्रकृतिग्रहणं न कर्तव्यमिति तत्र उक्तम्। यदा घुप्रकृतिमा इत्युच्यते तदा प्रनि मिनोति प्रनि मीनाति इत्यादौ मी धातोः मीयु धातोश्च यानि रूपाणि तत्र कुतः घुसंज्ञा न भवति मि इत्यस्य मी इत्यस्य च यतः तयोरपि मा प्रकृतित्वात् कुतः न भवति इत्याशङ्क्य तत्र समाधानम् अस्मिन् पाठ्यांशे उच्यते। दाधाग्वदाप् इति सूत्रस्य प्रथमतः भवतां सौकर्याय सामान्यतः अर्थः विव्रियते। दाधाः घु अदाप् इति पदच्छेदः, दाश्च धाश्च दाधाः इति इतरेतरयोगद्वन्द्वः अत्र स्वीक्रियते। इयमाशंका स्यात् दा इति एकं धा इति एकं कथं दाधाः इति बहुवचनमिति आशंका स्यात्। तत्र दारूपाणां धारूपाणां च अभिप्रेत्य इदं बहुवचनमिति भवद्भिः मन्तव्यम्।
एवञ्च दारूपाः धारूपाश्च घुसौञ्यकाः स्युः। अदाप् दाप् दैपोर् विना नाम दाप् इत्यस्य दैप् इत्यस्य च घुसौञ्या न भवति इति सूत्रस्य अर्थः। अनेन सूत्रेण दा इत्यस्य घुसौञ्या विधीयते इत्युक्तौ तत् दारूपं स्वाभाविक आकारान्तं स्यात् अथवा कृतात्ममपि स्यात्। कुतः मया उच्यते दो धातोः दो अवखण्डने इत्यस्मात् धातोः देङ् रक्षणे इत्यस्मात् धातोश्च अशिति प्रत्यये परे आदे च उपदेशे शिति इति सूत्रेण आत्मं भवति किल, तदानीं तद्रूपं स्वाभाविक आकारान्तं नास्ति कृतात्वं भवति। एवञ्च दारूपम् इत्युक्तौ स्वाभाविक आकारान्तदारूपं कृतात्वदारूपं च यत् उभयोरपि घुसौञ्या भवति। एवमेव धारूपस्य घुसौञ्या इत्युक्तौ धा इति यत् स्वाभाविकम् आकारान्तं वर्तते तस्य घुसौञ्या भवति। पश्यन्तु धेट् पाने इति धातोः अशिति प्रत्यये परे एकारस्य आत्वे धारूपं भवति, कृतात्वस्य तस्य धारूपस्यापि घुसौञ्या भवति। सिद्धान्तकौमुद्यां धेयात् इत्युदाहरणं दत्तं। तत्र डुधाय् धारणपोषणयोः इत्यस्मात् धातोः आशीर्लिङ्गिरूपं वा भवेत् अथवा धेट् पाने इत्यस्मात् धातोर्वा इदं रूपं भवेत्। सिद्धान्तकौमुद्यां धेट् पाने इत्यस्मात् धातोः इदम् उदाहरणं प्रदर्शितम्। धेट् पाने इत्यस्मात् धातोः आशीर्लिङि तिप्रत्यये इकारलोपे यासुट् परस्मैपदेषु उदात्तोङ् इत्यादि सूत्रेण यासुडागमे धे धातुगत एकारस्य आदे च उपदेशे शिति इति सूत्रेण आत्वे धा या तु इति जाते, धा यास् तु इति जाते सुट्तिथोः इति सूत्रेण सुडागमे धा याससु तु इति जाते सकारद्वयस्य स्कोसंयोगाद्योरन्ते च इति सूत्रेण लोपे धा यात् इति जाते किदासिषि इति सूत्रेण आर्धधातुक यासुटः कित्वात् किदासिषि इति सूत्रेण कित्वं संपन्नं भवति। अतः एर्लिङि इति सूत्रेण धागत आकारस्य एत्वे धेयात् इति रूपं भवति। अत्र धा रूपस्य दाधाग्भदाप् इति सूत्रेण घुसौञ्या सद्भावादेव एर्लिङि इति सूत्रेण एत्वं संपन्नं भवति। यतः एर्लिङि इति सूत्रे घुमास्यति इत्यादि सूत्रेण घु मा इत्यादयः अनुवर्तन्ते। घुमास्था गापा जहाति सां हलि इति घुमास्था गापा जहाति सां हलि इति सूत्रात् घुमास्था गापा जहाति साम् इत्यनुवर्तनात् घुसौञ्यकधातोः तत्र एत्व विधानात् अत्र एत्वं संपन्नं भवति। घुसौञ्यायां प्रकृतिग्रहणं षिदर्थम् इति महाभाष्ये वार्तिकम् आरब्धम्। दाधाग्भदाप् इति सूत्रेण नालं तस्मिन् सूत्रे प्रकृतिग्रहणं कर्तव्यम् इति। नाम दाधा प्रकृतयः घ्वदाप् इति सूत्रं संपन्नं भवति इति अस्माभिः संभावनीयम्। दारूपाणां धारूपाणां एवं दाधारूपाणां याः प्रकृतयः तासां
घुसंज्ञा भवति दाप् दैपोर्विना इति सूत्रार्थः सम्पन्नः भवति। किमर्थं प्रकृतिग्रहणम् अस्मिन् सूत्रे कर्तव्यम् इत्युक्तौ षिदर्थम् इति प्रयोजनम् उक्तम्। षिति प्रत्यये परे प्रयोजनं वर्तते इति तस्य आशयः। प्रा नी इत्युपसर्गद्वयपूर्वकात् देङ् रक्षणे इत्यस्मात् धातोः लटि आत्मनेपद तप्रत्यये शप्रत्यये प्रा नी दे आ ते इति जाते अत्र शपः षित् प्रत्यय परकत्वात् आदेश उपदेशे षिति इति सूत्रेण आत्मन्न भवति, किन्तु एचो यवायावः इति सूत्रेण अयादेशे प्रानिदयते इति भवति। अत्र दारूपत्वं नास्ति, दे रूपत्वमेव अस्ति। कथं दाधाग्वधाप् इति सूत्रेण घुसंज्ञा सिद्ध्यति। अतः प्रकृतिग्रहणे दारूपस्य दे इति प्रकृतिः अर्थात् दे इति सद्भावे अनन्तरम् एकारस्य आकारः भवति। अतः दारूपस्य इयं प्रकृतिः इति हेतोः अत्रापि दे इत्यस्यापि घुसंज्ञा भवति। घुसंज्ञायां नेर्गदनद पतपदे इत्यादि सूत्रेण नेह नकारस्य णत्वं भवति, प्रणिधयते इति रूपं भवति। एवं प्रणिधयते इत्यादावपि नत्वसिद्धिः प्रयोजनं प्रकृतिग्रहणस्य। धेट् पाने इत्यस्मात् धातोः लटि तप्रत्यये शप्रत्यये शपः षित्वात् आदेश उपदेशे षिति इति आत्वाभावे अयादेशे प्रणिधयते इति जाते। अत्रापि धारूपत्वं नास्ति, घुसंज्ञा न प्राप्नोति, परन्तु प्रकृतिग्रहणसद्भावात् धारूपस्य इयं धे प्रकृतिः भवति इति कृत्वा नेर्गद नद पतपदे इत्यादि सूत्रेण नेह नकारस्य णत्वं सिद्ध्यति, प्रणिधयते इति रूपं भवति। अतः प्रकृतिग्रहणे इदं प्रयोजनं महाभाष्ये उपपादितम्। घुसंज्ञायां प्रकृतिग्रहणं षिदर्थमिति वार्तिकारैः उक्तं, परन्तु भारद्वाजीयैस्तु अन्यादृशं वार्तिकं पठ्यते। घुसंज्ञायां प्रकृतिग्रहणं षिद्विकृतार्थम् इति इदं भारद्वाजीयं वार्तिकं। केवलं षिदर्थमेव प्रकृतिग्रहणम् इति नैव वक्तव्यं, किन्तु विकृतार्थमपि प्रकृतिग्रहणमिति वक्तव्यम्। षिदर्थं प्रकृतिग्रहणम् इत्यस्य प्रयोजनम् इतः प्रागेव मया उपपादितं। प्रणिधयते प्रणिधयते इत्यत्र देरूपस्य धेरूपस्य च घुसंज्ञासिद्धिः प्रयोजनमिति। तत्र षित्प्रत्ययपरकत्वात् आत्वं न भवति, अतः तत्र घुसंज्ञासिद्धिः प्रयोजनमिति। भारद्वाजीयैस्तु विकृतार्थमपि प्रकृतिग्रहणं कर्तव्यमिति उपपाद्यते। केवलं षिदर्थमेव न, विकृतार्थमपि वक्तव्यमिति। यत्र विकृतः आकारः वर्तते, नाम स्वतःसिद्धः आकारः न वर्तते, आदेशेन आकारः सम्पन्नो भवति, तत्रापि घुसंज्ञासिद्ध्यर्थं प्रकृतिग्रहणं कर्तव्यम् इति। पश्यन्तु, प्रणिदाता इति रूपं दो अवखण्डने इति धातोर्वा देङ् रक्षणे इति धातोर्वा नुल् तृचौ इति तृच् प्रत्ययः प्र नि दो अथवा दे तृ इति स्थिते तृच् प्रत्ययस्य अशित् प्रत्ययत्वेन आदेशोपदेशेषिति सूत्रेण आत्वे प्र नि दा तृ इति जाते। अत्र यद्यपि दारूपत्वम् अस्ति, परन्तु इदं दारूपं स्वाभाविकं नास्ति। अत्र दो धातोर्वा दे धातोर्वा ओकारस्य एकारस्य वा आत्वं कृतम्, अतः अयम् आकारः लाक्षणिकः। एवञ्च इदं दारूपं लाक्षणिकं सम्पन्नं। दाधाग्भदाप् इति सूत्रे प्रतिपदोक्तयोः
दाधारूपयोरेव घुसंज्ञा भवति न तु लाक्षणिकदारूपस्य लक्षणप्रतिपदोक्तयोः प्रतिपदोक्तस्यैव ग्रहणम् इति परिभाषया। यतः प्रतिपदोक्तं सद्यः उपस्थितं भवति, लक्षणाद्यनुसन्धानद्वारेण लाक्षणिकम् अनन्तरम् उपस्थितं भवति, अयमेव हेतुः परिभाषायाम्। इदमेव बीजम् इत्युच्यते। एवञ्च यत्र दो अवखण्डने देङ् रषणे इति धातुभ्यां तृच्प्रत्ययः कृतः तत्र दारूपस्य घुसंज्ञा सिद्धिरपि प्रकृतिग्रहणस्य प्रयोजनम्। एवं प्रणिधाता इत्यत्रापि धेट्पाने इत्यस्मात् धातोः तृच्प्रत्यये प्रानि धे तृ इति स्थिते आदेशोपदेशेषिति सूत्रेण आत्वे प्रानि धातृ इति जाते इदं धारूपं लाक्षणिकं स्वतः सिद्धं नास्ति। अतः लक्षणप्रतिपदोक्त परिभाषया घुसंज्ञा न प्राप्नोति, परन्तु घुसंज्ञायां प्रकृतिग्रहणं षड्विकृतार्थमिति प्रकृतिग्रहणकरणात् धारूपस्य धे इत्यस्य प्रकृतित्वात् अत्रापि घुसंज्ञा सिद्ध्यति। नेर्गदनदा इत्यादि सूत्रेण नेहनकारसणत्वं सिद्ध्यति। एवञ्च भारद्वाजीयैः इदं द्वयं प्रयोजनम् इति उपपादितम्। वस्तुतः इदं प्रयोजनं नास्ति इति प्रदीपे कैयटेन उपपादितं। यतः दोदद्घोः इति सूत्रे दः इति अस्ति, दत्तः इति रूपं भवति दाधातोः। तत्र धे धातोः ददादेशवारणार्थं तत्र दः इति तत्र उच्यते, न तु धा धातोः वारणाय तत्र दधातेर्हिः इति ह्यादेशविधानात्। एवञ्च लाक्षणिकग्रहणमपि भविष्यति इति तेन सूत्रेण, यतः धेट्पाने धातुः इति स्वीक्रियते, तत्रस्थः आकारः लाक्षणिकः। एवञ्च दोदद्घोः इत्यत्र दः इति ग्रहणात् लाक्षणिकस्यापि ग्रहणं सिद्ध्यति इति ज्ञायते एव। यैः न ज्ञायते तेषां सिद्ध्यर्थम् अर्थसिद्ध्यर्थम् इदं विकृतार्थमिति वक्तव्यम् इति भारद्वाजीय वार्तिकस्य अभिप्रायः इति प्रदीपे कैयटेन उपपादितं वर्तते। अत एव कात्यायनेन केवलं षिदर्थमित्येव उक्तं, न तु विकृतार्थमिति। दाधा प्रकृतयो घ्वदाप् इति न्यासः कर्तव्यः इति इदानीम् आगतम्। दाधा प्रकृतयः इत्यत्र कथं विग्रहः इति मया कश्चन विचारः क्रियते। यदि कर्मधारयः स्वीक्रियते, नाम दाधाश्च ताः प्रकृतयः इति यदि कर्मधारयः स्वीक्रियते तर्हि पुनः स एव दोषः। नाम दाधारूपाणामेव घुसंज्ञा भवति, याः दाधारूपाणां प्रकृतयः तासां घुसंज्ञा न सिद्ध्येत्। यदि षष्ठी तत्पुरुषः स्वीक्रियते, दाधानां प्रकृतयः दाधा प्रकृतयः यदि षष्ठी तत्पुरुषसमासः स्वीक्रियते, तदानीं किं भवति? दाधारूपाणां याः प्रकृतयः दो दे धे इति एतेषामेव घुसंज्ञा स्यात्, स्वतः सिद्ध दाधारूपाणां घुसंज्ञा न स्यात्। अत्र षष्ठी तत्पुरुषपक्षे इतः प्राक् मया दाधानां प्रकृतयः इत्युक्तं, वस्तुतः तत्र आतो धातोः इति आकारलोपे दाधां प्रकृतयः इति वक्तव्यमिति मया चिन्त्यते। भवतु। एवञ्च कर्मधारयपक्षेपि दोषः, षष्ठी तत्पुरुषपक्षेपि दोषः इति उभयदापि दोषः अत्र वर्तते। अतः इतरेतरयोगद्वन्द्वः अत्र आश्रियते इति मया उच्यते। दाश्च धाश्च प्रकृतयश्च दाधा प्रकृतयः इति, नाम दारूपाणां घुसंज्ञा भवति, धारूपाणां
घुसंज्ञा भवति दाधारूपाणां याः प्रकृतयः तासामपि घुसंज्ञा भवति इति सर्वम् अभिमतम् इष्टं सिद्धं भवति। अत्र काचन आशंका वर्तते। दाधाग्वधाप् इति सूत्रे प्रकृतिग्रहणं नैव कर्तव्यम्। अयि भोः शिदर्थं कर्तव्यम् इत्युक्तं किल, प्रणिदयते प्रणिधयते इत्यादौ देङ्रक्षणे धेट्पाने एवं दो अवखण्डने इति यत्र आत्मन्न भवति तत्र सिद्ध्यर्थं प्रकृतिग्रहणं कर्तव्यम् इति उक्तं किल इत्युक्तौ अत्र आशंका ईदूतौ च सप्तम्यर्थे इति सूत्रात् अर्धग्रहणम् अनुवर्तते। दाधारूपाणाम् एवं दाधां ये अर्थाः तद्विशिष्टानां च घुसंज्ञा भवति इति। इदानीं दो धातुर्वा दे धातुर्वा धा धातुर्वा नास्ति, धे धातुर्वा दो दे धे इति दाधारूपाणां धातूनाम् अर्धवन्तः ते धातवः इति कृत्वा तत्र घुसंज्ञा सिद्ध्यति इति। एवञ्च प्रकृतिग्रहणं नैव वक्तव्यम् इति। परन्तु अत्र इदं समाधानम् उच्यते तथा वक्तुं नैव शक्यते। अर्धग्रहणम् अनुवर्त्य अव्याप्तिवारणं नैव कर्तुं शक्यते। अव्याप्तेः वारणेपि अतिव्याप्तिः भवति। कथं? ददातिना समानार्थाः धातवः वर्तन्ते। राति रासति दाशति माहति प्रीणाति प्रभृतयः, तेषामपि घुसंज्ञा प्राप्नोति अर्धग्रहणे कुरुते सति, अथवा अर्धग्रहणस्य अनुवर्तनात् धातोः अर्धे उक्ते सति। अतः तथा नैव वक्तव्यं, किन्तु प्रकृतिग्रहणमेव कर्तव्यम् इति समाधानम्। एतावत्पर्यन्तं षिद्विकृतार्थं घुसंज्ञायां प्रकृतिग्रहणं कर्तव्यम् इति उपपादितं। परन्तु सिद्धान्तः उच्यते वस्तुतः घुसंज्ञायां प्रकृतिग्रहणं नैव कर्तव्यम् इति। अयि भोः प्रणिदयते प्रणिधयते इत्यादि षिदर्थेन प्रयोजनम् उपपादितं किल, तत्र प्रकृतिरूपाणां घुसंज्ञासिद्ध्यर्थं प्रकृतिग्रहणं कर्तव्यं किल इत्युक्तौ समाधानमिदं। प्रकृतिग्रहणं कर्तव्यं सत्यं, परन्तु दाधाग्वधाप् इति सूत्रे प्रकृतिग्रहणं न क्रियते। किन्तु नेर्गद नद पत पद घुमास्यति इत्यादि सूत्रे घु मा इत्यनयोः मध्ये प्रकृतिग्रहणं क्रियते। नेर्गद नद पत पद घु प्रकृति मास्यति इत्यादि रीत्या सूत्रं भवति। एवञ्च सूत्रस्य अर्थः नेः नकारस्य णत्वं भवति। गद नद पत पद घु घु प्रकृति, यतः प्रकृतिपदं घु शब्देन सम्बध्यते मा शब्देनापि सम्बध्यते मध्ये सत्वात्। एवञ्च घु प्रकृतीनामपि ग्रहणात् प्रणिदयते प्रणिधयते इत्यत्र घोः अभावेपि, नाम घुसंज्ञकधातोरभावेपि घुसंज्ञकधातोः प्रकृतेः सद्भावात् तत्र घुसंज्ञा सिद्ध्यति। घुसंज्ञायां सिद्धायां नेर्गदनद इत्यादि सूत्रेण नेह नकारस्य णत्वं भवति। प्रणिदयते प्रणिधयते इत्यादि रूपाणि सिद्ध्यन्ति। इदम् अवश्यं प्रकृतिग्रहणं तस्मिन् सूत्रे कर्तव्यं। प्रणिमयते प्रण्यमयता इत्यादि रूपसिद्ध्यर्थं तत्र नेर्गदनद इत्यादि सूत्रे घुमास्यति इति वर्तते। मारूपस्य योगे नेह नकारस्य णत्वं विहितं, परन्तु प्रणिमयते प्रण्यमयता इत्यत्र मेङ् धातुः माङ् धातुः नास्ति। तत्र मेङ् धातोः लटि तप्रत्यये शपि षित्प्रत्ययपरकत्वात् आत्वाभावे अयादेशे प्रणिमयते। मारूपत्वस्य अभावात् अत्र
नेह नकारस्य णत्वं न स्यात्। अतः यदि प्रकृतिग्रहणं क्रियते घुप् प्रकृति मा इति इदं प्रकृतिग्रहणं मा शब्देनापि सम्बध्यते। अतः मा शब्दस्य प्रकृतेरपि योगे नेह णत्वं भवति इति अर्थस्य सिद्धत्वात् प्रणिमयते इति रूपं सिद्धं भवति। यतः मारूपस्य प्रकृतिः मे भवति। एवमेव लङि प्रण्यमयत प्रानि अमयत इत्यत्रापि मे धातोः लटि तप्रत्यये शपि अयादेशे प्रानि अडागमे प्रानि अमयत इति जाते अत्रापि मा रूपस्य प्रकृतेः मे इत्यस्य सद्भावात् नेह नकारस्य भवति प्रण्यमयता इति रूपं सिद्ध्यति। एवञ्च अवश्यं नेर्गदनद पतपद घुप् प्रकृति मा स्यति हन्ति याति वाति इत्यादि रीत्या सूत्रकरणात् घोः प्रकृतेरपि संग्रहात् प्रणिधयते प्रणिधयते इत्यादि रूपाणि सिद्ध्यन्ति इति तत्र सूत्रे अर्थात घुसंज्ञा सूत्रे प्रकृतिग्रहणं नैव कर्तव्यम्। एतावत् पर्यन्तं दाधाघ्वदाप् इति सूत्रे प्रकृतिग्रहणं नैव कर्तव्यं। प्रणिधयते प्रणिधयते इत्यादि रूपाणि सिद्ध्यन्ति। कथं? नेर्गदनद पतपद घुप् प्रकृति मा इति न्यासकरणात् इति उक्तम्। एवञ्च घुप् प्रकृतेरपि नत्वविधायकसूत्रे ग्रहणात् प्रणिधयते प्रणिधयते इत्यादि रूपाणि सिद्ध्यन्ति। परन्तु घुप् प्रकृति मा इत्युक्तत्वात् मा प्रकृतेः ग्रहणमिति यद्युच्यते प्रनिमिनोति प्रनिमीनाति इत्यादौ नत्वं कुतो न भवति इत्याशंका वर्तते। डु मि प्रक्षेपणे इति धातुः प्रा नि इति उपसर्गद्वयपूर्वकात् मियु धातोः स्वादिगणपठितात् लटि तिपि स्वादिभ्यः स्नुः इति स्नुप्रत्यये प्र नि मि नु ति इति जाते। तत्र नुगत उकारस्य सार्वधातुकार्धातुकयोः इति गुणे प्रनि मिनोति इति भवति। अत्र मी इति मारूपस्य प्रकृतिः भवति किल। अतः मा प्रकृतेः सद्भावात् कुतः नेर्गदनद इत्यादि सूत्रेण नत्वं न भवति इति आशंका। एवमेव प्रा नि इति उपसर्गद्वयपूर्वकात् मी हिंसायाम् इत्यस्मात् धातोः लटि तिपि क्रियादिभ्यः स्ना इति स्ना प्रत्यये प्रनि मीनाति इति जाते। अत्रापि मा रूपस्य प्रकृतिः मी इति वर्तते इति कृत्वा तेन योगे नेर्गदनद इत्यादि सूत्रेण नत्वं कुतो न भवति इति। मीनाति मिनोत्योरपि मा प्रकृतित्वात् इति। अत्रेदं समाधानम्। अयुभोः प्रकृतिग्रहणं मास्तु। तदानीं प्रणिमाता प्रणिमातुं प्रणिमातव्यम् इत्यादौ तत्र नत्वं कुतो न भवति इति किञ्चित् आलोचयामः। अक्रियमाणेपि प्रकृतिग्रहणे मीयु धातोर्वा तृच् प्रत्यये तुमुन् प्रत्यये वा अथवा तव्यत् प्रत्यये वा येज् विषय अशित् प्रत्यय परकत्वात् मीनाति मिनोति देङ्गान् ल्यपि च इति सूत्रेण आत्वे प्रणिमातृ
प्रणिमातुं प्रणिमातव्य एवं जाते तत्र मारूपं वर्तते। नेर्गद नद पत पद घु मा स्यति इत्यादि सूत्रेण मारूपस्य सद्भावात् तेन योगे कुतः णत्वं न भवति इत्युक्तौ भवद्भिः किं वक्तव्यम्? आकारान्तस्य ङितः तत्र ग्रहणम् इति भवद्भिः वक्तव्यम् अवश्यं। नाम माङ् इत्यस्य ग्रहणम् इति अवश्यं वक्तव्यम्। इदानीम् इदम् आकारान्तं रूपं नास्ति, नाम आकारान्तधातुः नास्ति। तत्र मी इति धातु वर्तेते। तयोः धात्वोः मीनाति मिनोति इत्यादिना आत्वं कृतं। माङ् रूपत्वं नास्ति। यदि मेङ् माने इति धातुः स्वीक्रियते तत्रापि माङ् रूपत्वम् अस्ति। नानुबन्धकृतमनेजं तत्त्वमिति तत्र आत्वकरणात् माङ् रूपत्वात्। परन्तु मी धातोः मीय धातोश्च माङ् रूपत्वं नास्ति इति कृत्वा तत्र णत्वं न भवति इति अवश्यं वक्तव्यम्। एवञ्च नेर्गद नद पत पदेत्यादि सूत्रे प्रकृतिग्रहणे अक्रियमाणेपि आकारान्तस्य ङितः ग्रहणमिति अवश्यं वक्तव्यं। प्रकृतिग्रहणे क्रियमाणेपि तदेव अस्माभिः उच्यते आकारान्तस्य ङितः ग्रहणमिति। एवञ्च प्रणिमिनोति प्रणिमीनाति इत्यादौ णत्वं वार्यते। एवञ्च नेर्गद नद पतपदेत्यादि सूत्रे घु प्रकृतिमा इति रीत्या प्रकृतिग्रहणकरणात् तत्र प्रणिदयते प्रणिधयते इत्यादि रूपाणां सिद्धत्वात् दाधाग्भदापिति सूत्रे प्रकृतिग्रहणं नैव कर्तव्यम्।